सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवतमहापुराणं नान्गावद् स्कन्दम् अथ षड्विंशोऽध्यायः। नारद उवाच स एकदा महेश्वासो रतं पञ्चाश्वमाशुकं द्विशं द्विचक्रम् एकाक्षं त्रिवेणुं पञ्चबन्धुरम् एकरंश्येकधमनम् एकनीडं द्विकुभरं पञ्चप्रहरणं सप्त वरूतं पञ्चविक्रमं हैमोपस्करमारुह्य स्वर्णवर्माक्षयेषु दिः एकादशचमूनाथः पञ्चप्रस्थम् अगाध्वनं चचार मृगयां तत्र दृप्तात्येषु कार्मुकः विहाय जायामथ दर्हां मृगव्यसनलालसः आसुरीं वृत्तिमाश्रित्य घोरात्मा निरनुग्रहः न्यहनन्निशितैर्भाणैः वनेषु वनगोचरान् तीर्थेषु प्रतिदृष्टेषु राजा मेध्यान् पशून् वने यावद्धर्तमलं लुब्धो हन्यादिति नियम्यते। य एवं कर्म नियतं विद्वान् कुर्वीत मानवः कर्मणा तेन राजेन्द्र ज्ञानेन न स लिप्यते। अन्यथा कर्म कुर्वाणो मानारूढो निबध्यते गुणप्रवाहपतितो नष्टप्रज्ञो व्रजद्यदः। तत्र निर्भिन्नगात्राणां चित्रवाग्जैशिलीमुखैः विप्लवो बुद्धुक्कितानां दुस्सह करुणात्मनां शशान् वराहान् महिषान् गवयान् रुरुशल्यकान् मेध्यानन्यांश्च विविधान् विनिघ्नन् श्रममध्यगात्। ततः क्षुत्रुड्परिश्रान्तो निवृत्तो गृहं येयिवान् कृतस्नानोचिताहारः संविवेशगतक्लमः आत्मानम् अर्घयाञ्चक्रे धूपालेपस्रगादिभिः साद्वलङ्कृतसर्वाङ्गो महिष्यामादधे मनः। तृप्तो हृष्टः सुधृप्तश्च कन्धर्पाकृष्टमानसः न व्यचष्टवरारोहां गृहिणीं गृहं येधिनीम् अन्तःपुरस्त्रियोऽपृच्छत् विमना इव वेदिशत् अपि वः कुशलं रामाः सेश्वरीणां यथा पुरा न तथैर्तर्हि रोचन्ते गृहेषु गृहसम्पदः। यदि न स्याद् गृहे माता पत्नी वा पतिदेवता व्यङ्ग्ये इव प्राज्ञः को नामासीत दीनवत्। क्व वर्तते सा ललना मज्जन्तं व्यसनार्णवे या माम् उद्धरते प्रज्ञां दीपयन्ती पदे पदे। रामावुचुः नरनाथ न जानीमः त्वत्प्रिया यद्व्यवस्यति भूतले निरवस्तारे शयानां पश्य शत्रुघ्न्। नारद उवाच पुरञ्जनः स्वमहिषीं निरीक्ष्यावधूतां भुवि तत्सङ्गोन्मथितज्ञानो वैक्लव्यं परमं ययौ सान्त्वयन् श्लक्ष्णया वाचा हृदयेन विधूयता प्रेयस्या स्नेहसंरम्भ लिङ्गमात्मनि नाभ्यगात्। अनुनिन्येत शनकैर्वीरो अनुनयको विदः
पस्पर्शपादयुगलम् आह चोत्सङ्गलालितां। पुरञ्जन उवाच नूनं त्वक्कृतपुण्यास्ते भृत्या येष्वीश्वराशुभे कृतागस्वात्मसात् कृत्वा शिक्षादण्डं न युञ्जते। परमोऽनुग्रहो दण्डो भृत्येषु प्रभुनार्पितः बालो न वेद तत्तन्वी बन्धुकृत्यममर्शनः। सा त्वं मुखं सुधति शुभ्रुवानुरागभार व्रीडा विलम्ब विलसद्हासितावलोकं नीलालकालिभिरुपस्कृतमुन्नसं नग स्वानां प्रदर्शय मनस्विनि वल्गुवाक्यं तस्मिन् ददे तममहं तव वीरपत्नी योऽन्यत्र भूसुरकुलात् कृतगिल्बिषस्तं पश्येन वीतभयमुन्मुदितं त्रिलोक्याम् अन्यत्र वै मुररिपोर्यितरत्र दासात् वक्त्रं न ते वितिलकं मलिनं विहर्षं संरम्भभीमम् अविमृष्टमपेतरागं पश्येस्तनावपि शुचोपहतौ सुजातौ बिम्बादरं विगतकुङ्कुमपङ्करागं तन्मे प्रसीद सुहृदः कृतकिल्बिषस्य स्वैरं गतस्य मृगयां व्यसनातुरस्य खाद्धेवरं वशगतं कुसुमास्त्रवेग विसृस्तपौंस्नं उशती न भजेत कृत्ये। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पुरञ्जनोपाख्याने षड्विंशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।